वाहनं कुत्र सर्वाधादस्य चासनम् स्वच्छस्य पाद्यमद्यं च शुद्धस्य च मनं कुतः निर्मलस्य कुतस्नानं वस्त्रं विश्वोदरस्य च निरालम्बस्योपवीतम् पुष्पं निर्वासनस्य च निर्लेपस्य कुतो गन्धो रम्यस्याभरणं कुतः नित्यतृप्तस्य नैवेद्यं ताम्बूलञ्च कुतो विभो प्रदक्षिणा हृद्वयस्य कुतो नतिः वेदवाक्यैरवेद्यस्य कुत स्तोत्रम् विधीयते स्वयं प्रकाशरूपस्य कुतो नीराजनं विभो अन्तर्बहित्य पूर्णस्य कधुमद्वासनं भवेत् एवमेव पुरा पूजा सर्वावस्थासु सर्वदा एकबुद्ध्या तु देवेश विधेया ब्रह्मवित्तमयीः प्रातः स्मरामि परमेश्वरवक्त्रपद्मम् पालाक्षकीलपरिशोषितपञ्चबाणम् भस्मत्रिपुण्डरचितं पणिकुण्डलाढ्यम् कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खड्वाङ्गशूलहरिणा हि पिनाकयुक्ता गौरी कपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिभासमानां प्रातर्नमामि परमेश्वरपादपद्मम् पद्मोद्भवामरमुनीन्द्रमनो निवासं पद्माक्षनेत्रसरसीरुहपूजनीयं पद्माङ्कुशध्वज प्रातः स्मरामि परमेश्वर पुण्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं गणकपद्धविभासमानं विभूषित वामभागम् प्रातस्मरामि परमेश्वर पुण्यनामा श्रेयप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कविकल्मिषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां गोकोटिदानफलदं स्मरणेन पुंसाम् पूर्णास्यावाहनं कुत्र सर्वाधारस्य चासनं स्वच्छस्य पाद्यमद्यं च शुद्धस्य च मनम् कुतः निर्मलस्य कुतस्नानं वस्त्रं विश्वोदरस्य च निरालम्बस्योपवीतं पुष्पं निर्वासनस्य च निर्लेपस्य कुतो गन्धो रम्यस्याभरणं कुतः नित्यतृप्तस्य नैवेद्यं ताम्बूलञ्च कुतो विभू प्रदक्षिणा जनन्तस्य कृद्वयस्य कुतो नतिः वेदवाक्यैरवेद्यस्य कुत स्तोत्रम् विधीयते स्वयं प्रकाशरूपस्य कुतो नीराजनं विभो अन्तर्बहित्य पूर्णस्य कधुमद्वासनं भवेत् एवमेव पुरा पूजा सर्वावस्थासु सर्वदा एकबुद्ध्या तु देवेश विधेया ब्रह्मवित्तमयीः प्रातः स्मरामि परमेश्वरवक्त्रपद्मम् पालाक्षकीलपरिशोषितपञ्चबाणं भस्मत्रिपुण्डरचितं पणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खड्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिज्युतिभासमानां प्रातर्नमामि परमेश्वरपादपद्मम् पद्मोद्भवामरमुनीन्द्रमनो निवासं पद्माक्षनेत्रसरसीरुहपूजनीयम् पद्माङ्कुशध्वज प्रातस्मरामि परमेस्वर परमेश्वर पुण्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं गणकपद्धविभासमानं काचायनीतनु विभूषित वामभागम् प्रातस्मरामि स्मरामि परमेश्वर पुण्यनामा श्रेयप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कविकल्मिषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां गोकोटिदानफलदं स्मरणेन पुंसाम् पूर्णास्यावाहनं कुत्र सर्वाधारस्य चासनं स्वच्छस्य पाद्यमर्ज्यं च मनं कुतः निर्मलस्य कुतस्नानं वस्त्रं विश्वोदरस्य च निरालम्बस्योपवीतं पुष्पं निर्वासनस्य च निर्लेपस्य कुतो गन्धो रम्यस्याभरणं कुतः नित्यतृप्तस्य नैवेद्यं ताम्बूलञ्च कुतो विभू प्रदक्षिणा जनन्तस्य कृद्वयस्य कुतो नतिः वेदवाक्यैरवेद्यस्य कुत स्तोत्रम् विधीयते स्वयं प्रकाशरूपस्य कुतो नीराजनम् विभो अन्तर्बहि पूर्णस्य कधुमद्वासनं भवेत् एवमेव पुरा पूजा सर्वावस्थासु सर्वदा एकबुद्ध्यातु देवेश विधेया ब्रह्मवित्तमयीः प्रातः स्मरामि परमेश्वरवक्त्रपद्मम् पालाक्षकीलपरिशोषितपञ्चबाणम् भस्मत्रिपुण्डरचितं पणिकुण्डलाढ्यम् कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् ख्वाङ्गशूलहरिणाहि पिनाकयुक्ता गौरी कपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिभासमानां प्रातर्नमामि परमेश्वरपादपद्मम् पद्मोद्भवामरमुनीन्द्रमनो निवासम् पद्माक्षनेत्र सरसीरुह पूजनीयम् पद्माङ्कुशध्वज प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं गणकपद्धविभासमानं काचायनीतनुविभूषित वामभागं प्रातः स्मरामि परमेश्वर पुण्यनामा श्रेयप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कविकल्मिषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां गोकोटिदानफलदं स्मरणेन पुंसाम् पूर्णास्यावाहनं कुत्र सर्वाधारस्य चासनं स्वच्छस्य पाद्यमद्यं च शुद्धस्य च मनं कुतः निर्मलस्य कुतस्नानं वस्त्रं विश्वोदरस्य च निरालम्बस्योपवीतम् पुष्पं निर्वासनस्य च निर्लेपस्य कुतो गन्धो रम्यस्याभरणं कुतः नित्यतृप्तस्य नैवेद्यं ताम्बूलञ्च कुतो विभू प्रदक्षिणा जनन्तस्य हृद्वयस्य कुतो नतिः वेदवाक्यैरवेद्यस्य कुतस्तोत्रं विधीयते स्वयं प्रकाशरूपस्य कुतो नीराजनं विभो अन्तर्बहित्य पूर्णस्य कधुमद्वासनं भवेत् एवमेव पुरा पूजा सर्वावस्थासु सर्वदा एकबुद्ध्या तु देवेश विधेय ब्रह्मवित्तमयीः प्रातः स्मरामि परमेश्वर भस्मत्रिपुण्डरचितं पणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं प्रातर्भजामि परमेश्वरबाहुदण्डान् खड्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिज्युतिभासमानां प्रातर्नमामि परमेश्वरपादपद्मम् पद्मोद्भवामरमुनीन्द्रमनो निवासं पद्माक्षनेत्रसरसीरुह पूजनीयम् पद्माङ्कुशध्वज प्रातः स्मरामि परमेश्वर पुण्यमूर्तिम् कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं गणकपद्धविभासमानं काचायनीतनुविभूषित वामभागं प्रातस्मरामि परमेश्वर पुण्यनामा श्रेयप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कविकल्मिषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां गोकोटिदानफलदं स्मरणेन पुंसाम् इति महेश्वरपञ्चरत्नस्तोत्रं सम्पूर्णम्